येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। नमो नमः। अहं श्रीनिकेतनाथपाण्डेयः इदानीं काशीहिन्दूविश्वविद्यालयस्य संस्कृतविद्याधर्मविज्ञानसंकाये व्याकरणविभागे शोधच्छात्रत्वेन कार्यरतोऽस्मि। तत्र इन्द्रश्चान्द्रं काशकृत्स्नम् आपिशली शाकटायनं पाणिन्यमरजैनेन्द्राः जयन्त्यष्टौ च शाब्दिकाः इति आचार्येण भोपदेवेन कविकल्पद्रुमे उक्तम्। तत्र येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् इत्यादौ आम्नाय समाम्नाय शब्दयोः वेदे एव श्रवणात् पाणिनीयव्याकरणस्य वैदिकत्वं सिद्धम्। इदानीं पाणिनीये व्याकरणेपि कल्पितं भेदद्वयम् अस्माभिः दृश्यते। तत्र प्राचीनवैयाकरणाः नव्यवैयाकरणाश्च। तेषु काशिकावृत्तिग्रन्थः प्रक्रियाकौमुदीग्रन्थः इत्येते ग्रन्थाः प्राचीनसम्प्रदायस्य प्रसिद्धाः ग्रन्थाः। इदानीं नव्यवैयाकरणे सर्वादौ भट्टोजिदीक्षित आचार्यः भट्टोजिदीक्षितः एभिः आचार्यैः सिद्धान्तकौमुदी ग्रन्थः अथ च सिद्धान्तकौमुद्यां स्वोपज्ञ प्रौढमनोरमा टीका एभिः विरचिता। तेषु सिद्धान्तकौमुद्यां सर्वादौ संज्ञाप्रकरणं परिभाषाप्रकरणम् अथ च संज्ञापरिभाषाप्रकरणानन्तरं सन्धिप्रकरणम् एभिः आरब्धम्। तत्र सन्धिप्रकरणे सर्वादौ अत्सन्धिप्रकरणं प्रकृतिभावप्रकरणं हलसन्धिप्रकरणं विसर्गसन्धिप्रकरणं स्वादिसन्धिप्रकरणं च। अत्र कैश्चित् प्रकृतिभावस्य अत्सन्धौ एव अन्तर्भावः अस्ति इति मन्यते, कैश्चित् भिन्नं प्रकरणमस्ति इति स्वीक्रियते। तत्र प्रकृतिभावप्रकरणे एकं सूत्रमस्ति अप्लूतवदुपस्थिते। षड्विधसूत्राणि भवन्ति इति अस्माभिः सर्वैः ज्ञायते। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रलक्षणम् इति। तत्र षड्विधसूत्रेषु अतिदेशसूत्रस्य लक्षणं किम् इति विचिकित्सायाम् उच्यते वत् घटितत्वम् अतिदेशत्वम्। यस्मिन् सूत्रे वत् इति पदं श्रूयते तत् सूत्रम् अतिदेशसूत्रम् इति अतिदेशसूत्रसामान्यलक्षणम्। अत्र अस्मिन् सूत्रे अप्लूतवत् इत्यत्र वत् इति पदं श्रूयते। वत् इति पदं श्रूयते अत एव अस्माभिः विज्ञायते यत् अप्लूतवदुपस्थिते इति इदम् अतिदेशसूत्रम् इति। अतिदेशसूत्रस्य कार्यं किम् इति प्रश्नः भवति। तदानीमुच्यते अतस्मिन् तद्बुद्धित्वारूपः, नाम अप्लूते प्लूते अप्लूतत्वारूपः अनेन सूत्रेण विधीयते। वस्तुतस्तु प्लूतः एव, परन्तु तस्मिन् प्लूते अप्लूतत्वस्य आरोपः प्रकृतसूत्रेण विधीयते। किं निमित्तमपेक्षते इत्यादिकं सर्वं पश्यामः। सर्वादौ अप्लूतेन तुल्यम् अप्लूतवत् इति। उपस्थितत्वं नाम किम् इति विचिकित्सायां महाभाष्यकारेण उक्तं किमिदम् उपस्थितत्वं नाम अनार्षम् इति करणम् इति। अनार्षम् इति करणम् इत्युक्ते किम्? न आर्षम् अनार्षम्। ऋषिभिः यत् प्रोक्तं तत् आर्षम् इत्युच्यते। न आर्षम् अनार्षम् इत्युक्ते अलौकिकम् इत्युक्ते लौकिकम् इत्यर्थः, अवैदिकं लौकिकम् इत्यर्थः। नाम लोके यत् प्रयुज्यते तादृशः इति शब्दः। उपस्थितत्वं नाम लोके प्रयुज्यमानः इति शब्दः। अप्लूतवत् भवति इति शब्दे परे अप्लूतवत् भवति। अत्र सप्तमी निर्देशत्वात् तस्मिन् इति निर्दिष्टे पूर्वस्य इति शास्त्रेण यत् कार्यं भवति तत् अव्यवहितपूर्ववर्तिनः भवति। तस्मात् एतत् सर्वम् आदाय सिद्धान्तकौमुद्यां भट्टोजिदीक्षितैः उच्यते
उपस्थितः अनार्षः इति शब्दः। उपस्थितः अनार्षः इति शब्दः तस्मिन् परे प्लूतः अप्लूतवत् भवति। नाम उदाहरणमाध्यमेन पश्यामः। तत्रैव तैः उदाहरणं प्रदत्तं शुश्लोक इति। शुश्लोकेति अत्र ककारः ककारोत्तरवर्तिः अकारः सः अकारः प्लूतः, अतः प्लूतः वर्तते, तस्मात् परे अच् प्रत्याहारस्थः इकारः वर्तते इति घटकः इकारः। वस्तुतस्तु अत्र प्लूतप्रगृह्या अचिनित्यम् इत्यनेन शास्त्रेण प्रकृतिभावस्य प्राप्तिः वर्तते, परन्तु सः प्रकृतिभावः कदा भवति? यदा प्लूतात् परे अच् प्रत्याहारस्थः वर्णः भवेत्। परन्तु अत्र प्लूतः अपि अस्ति, ततः अच् प्रत्याहारस्थः वर्णः अपि अस्ति, परन्तु अनेन अतिदेशशास्त्रेण अतस्मिन् तद्बुद्धित्वारूपे कृते ककारोत्तरवर्तिः यः अकारः तस्य प्लूतत्वे सत्यपि तस्मिन् प्लूते अप्लूतवत् अतिदेशः विधीयते। अप्लूतवत् अतिदेशे जाते इदानीं प्लूताभावे सति प्लूतप्रगृह्या अचिनित्यम् इति सूत्रमत्र न प्रवर्तते। प्लूतप्रगृह्या अचिनित्यम् इति सूत्रं न प्रवर्तते इति कृत्वा प्रकृतिभावः अत्र न भवति। प्रकृतिभावः न भवति, अत एव आद्गुणः इत्यनेन शास्त्रेण गुणादिकं कृत्वा गुणं कृत्वा वर्णसम्मेलनं च कृत्वा शुश्लोकेति इति रूपं भवति। तत्र अयं मन्त्रः तैत्तरीयशाखायाः मन्त्रः। अत एव पदकारैः पदपाठकाले इति शब्दः प्रयुज्यते। इति शब्दे परे अप्लूतस्य अप्लूतवद्भावः भवति। इति शब्दः पदकारैः प्रक्षिप्तत्वात्, वस्तुतस्तु मन्त्रे तादृशः इति शब्दः नास्ति, परन्तु पदकारैः इति शब्दस्य प्रक्षेपः क्रियते इति कृत्वा पदकारप्रक्षिप्तत्वात् इति शब्दः लौकिकः। अथ च प्रकृतसूत्रेण लौकिके इति शब्दे परे प्लूतस्य अप्लूतवद्भावः विधीयते। एतस्य सर्वस्यापि व्याख्यानस्य तत्रैव दीक्षितैः तात्पर्यम् उच्यते। अत्र वस्तुतः पाठान्तरमस्ति। तच्च अप्लूतकार्यं यणादिकं भवति। तत्र सिद्धान्तकौमुद्याम् उक्तम् अप्लूतकार्यं यणादिकं भवति, प्लूतकार्यं प्रकृतिभावं न भवति इति अर्थः। उभयोः अर्थस्तु अयमेव यत् प्रकृतिभावं त्याज्य प्रकृतिभावं विहाय अन्यत् सर्वं कार्यं यत् प्राप्तं तद्भवति इति कृत्वा शुश्लोक इति इत्यादौ अस्माभिः दृष्टं यत् आद्गुणः इत्यनेन इति शब्दे परे गुणः भवति, शुश्लोकेति इति रूपं निष्पन्नम्। इदानीं ग्रन्थकाराणां काचित् शैली वर्तते। तां शैलीम् आदाय तैः सर्वत्रापि सूत्रेषु पदकृत्यं विधीयते। प्रायः सर्वत्रापि विहितं तैः। अत्रापि अप्लूतवत् उपस्थिते इत्यादौ वत् ग्रहणं किमर्थं क्रियते इति तैः मूले उक्तं वत् किम् इति। तदानीमुच्यते यदि अप्लूत इत्येव उच्येत चेत् का हानिः, को दोषः? यदि अप्लूत इत्येव उच्येत चेत् को दोषः? तदानीमुच्यते अप्लूत एव विधीयेत, प्लूतश्च निषिध्येत। यदि अत्र प्रकृतसूत्रेण अप्लूतवद्भावः न क्रियते, परन्तु अप्लूतस्य एव साक्षात् विधानं विधीयते चेत् का हानिः? तदानीम् अग्नि इति इत्यादौ इकारः प्लूतः। एकाकारिका अस्मिन् विषये स्मर्यते यत् एकमात्रो भवेत् ह्रस्वो, द्विमात्रो दीर्घ उच्यते, त्रिमात्रस्तु प्लुतो ज्ञेयो व्यञ्जनं चार्धमात्रिकम्। अनया उच्चारणेन च विज्ञायते यत् अग्नि इति इत्यादौ
इकारः प्लूतः त्रैमात्रिकः इकारः। यदि अनेन सूत्रेण अप्लूतवत् न विधीयते, अप्लूत इत्येव विधीयते चेत् अग्नि इति इत्यादौ यः प्रकृतिभावः तत्र इकारः त्रैमात्रिकः न श्रूयेत, अपि तु अप्लूतविधानसामर्थ्यात् द्विमात्रिकः एकमात्रिकः वा द्विमात्रिकः एव इकारः श्रूयेत। स च इष्टं नास्ति, अत एव अप्लूतवत् इति सूत्रे वत् ग्रहणं कृतम्। अनेन वत् ग्रहणेनैव ज्ञायते यत् अस्माभिः तत्र त्रैमात्रिकम् इकारम् इष्टमस्ति इति, अत एव अग्नि इति। अत्र प्रश्नः भवति, कथम् अग्नि इति इत्यादौ सन्धिकार्यं न भवति? सन्धिकार्यं न भवति, क्वचित् सन्धिकार्यं न भवति। तस्य टीकाकारैः उक्तं यत् संहितायाः अविवक्षया न सन्धिकार्यम् इति। अतएव यदा संहिता न भवति तदा शुश्लोक इति रूपम्, अथ च यदा संहितायाः विवक्षा भवति तदानीम् आद्गुणः इत्यनेन शास्त्रेण गुणं कृत्वा अस्माभिः शुश्लोकी इति रूपं साधनीयम् इत्यलम्। अस्तु, धन्यवादाः।